श्रीमद्वाल्मीकीय रामायणे सुन्दरकाण्डम् अथ प्रथमः सर्गः। ततो रावणनीतायाः सीतायाः शत्रुकर्षणः इयेष पदमन्वेष्टुम् चारणाचरिते पथि दुष्करम् निष्प्रतिद्वन्द्वम् चिकीर्षन् कर्मवानरः समुदग्रशिरो ग्रीवो गवाम् पतिरिवा बभौ अथ वैदूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचार यथा सुखम् द्विजान् वित्रासयन् धीमानुरसापादपान् हरन् मृगांश्च सुबहून् निघ्नन् प्रवृद्ध इव केसरी नीललोहितमाञ्जिष्ठपद्मवर्णैः सितासितैः स्वभावसिद्धैर्विमलैर्धातुभिः समलङ्कृतम् कामरूपिभिराविष्टमभीक्ष्णम् सपरिच्छदैः यक्षकिन्नरगन्धर्वैर्देवकल्पैः सपन्नगैः सतस्य गिरिवर्यस्य तले नागवरायुते तिष्ठन् कपिवरस्तत्र ह्रदे नाग इवा बभौ ससूर्याय महेन्द्राय पवनाय स्वयम्भुवे भूतेभ्यश्चाञ्जलिम् कृत्वा चकारगमने मतिम् अञ्जलिम् प्राङ्मुखम् कुर्वन् पवनायात्मयोनये ततो हि ववृधे गन्तुम् दक्षिणो दक्षिणाम् दिशम् प्लवगप्रवरैर्दृष्टः पवने कृतनिश्चयः ववृधे रामवृद्ध्यर्थम् समुद्र इव पर्वसु निष्प्रमाणशरीरः सन्लिलङ्घयिषुरर्णवम् बाहुभ्याम् पीडयामास चरणाभ्याम् च पर्वतम् स च चालाचलश्चाशु मुहूर्तम् कपिपीडितः तरूणाम् पुष्पिताग्राणाम् सर्वम् पुष्पमशातयत् तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वतः संवृतः शैलो बभौ पुष्पमयो यथा तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः सलिलम् सम्प्रसुस्रावमदमत्त इव द्विपः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रीतिर्निर्वर्तयामास काञ्चनाञ्जनराजतीः मुमोच च शिलाः शैलो विशालाः समनःशिलाः मध्यमेनार्चिषा जुष्टो धूमराजेरिवानलः हरिणा पीड्यमानेन पीड्यमानानि सर्वतः गुहाविष्टानि सत्त्वानि विने दुर्विकृतैश्वरैः समहान् सत्त्वसन्नादः शैलपीडानिमित्तजः पृथिवीम् पूरयामास दिशश्चोपवनानि च शिरोभिः पृथुभिर्नागाव्यक्तः स्वस्तिकलक्षणैः वमन्तः पावकम् घोरम् ददंशुर्दशनैः शिलाः तास्तदा सविषैर्दष्टाः कुपितैस्तैर्महाशिलाः जज्ज्वलुः पावकोद्दीप्ता बिभिदुश्च सहस्रधा यानि त्वौषधजालानि तस्मिन् जातानि पर्वते विषघ्नान्यपि नागानाम् न शेकुः शमितुम् विषम् भिद्यते यम् गिरिर्भूतैरिति मत्वा तपस्विनः त्रस्ता विद्याधरास्तस्मादुत्पेतु स्त्रीगणैः सह पानभूमिगतम् हित्वा हैममासवभाजनम् पात्राणि च महार्हाणि करकांश्च हिरण्मयान् लेह्यानुच्चावचान् भक्ष्यान् मांसानि विविधानि च आर्षभाणि च चर्माणि खड्गांश्च कनकत्सरून् कृतकण्ठगुणाः क्षीबा रक्तमाल्यानुलेपनाः रक्ताक्षाः पुष्कराक्षाश्च गगनम् प्रतिपेदिरे हारनूपुरकेयूरपारिहार्यधरा स्त्रियः विस्मिताः सस्मितास्तस्थुराकाशे रमणैः सह दर्शयन्तो महाविद्याम् विद्याधरमहर्षयः सहितास्तस्थुराकाशे वीक्षाञ्चक्रुश्च पर्वतम् शुश्रुवुश्च तदा शब्दमृषीणाम् भावितात्मनाम् चारणानाम् च सिद्धानाम् स्थितानाम् विमलेऽम्बरे एष पर्वतसङ्काशो हनुमान्मारुतात्मजः तितीर्षति महावेगः समुद्रम् वरुणालयम् रामार्थम् वानरार्थम् च चिकीर्षन् कर्म दुष्करम् समुद्रस्य परम् पारम् दुष्प्रापम् प्राप्तुमिच्छति
इति विद्याधरावाचः श्रुत्वा तेषाम् तपस्विना तमप्रमेयम् ददुषः पर्वते वानरर्षभम् दुधुवे च सरोमाणि चकम्पे चानलोपमः ननाद च महानादम् सुमहानिवतो यदः आनुपूर्व्या च वृत्तम् तल्लाङ्गूलम् रोमभिश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगम् तस्य लाङ्गूलमाविद्धमतिवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रियमाणो महोरगः बाहू संस्तम्भयामास महापरिघसन्निभौ आससादकपिः कट्याम् चरणौ सञ्चुकोच च संहृत्य च भुजौ श्रीमांस्तथैव च शिरोधराम् तेजः सत्त्वम् तथा वीर्यमाविवेश स वीर्यवान् मार्गमालोकयन् दूरादूर्ध्वप्रणिहिते क्षणः रुरोधहृदये प्राणानाकाशमवलोकयन् पद्भ्याम् दृढमवस्थानम् कृत्वा स कपिकुञ्जरः निकुच्य कर्णौ हनुमानुत्पतिष्यन् महाबलः वानरान् वानरश्रेष्ठ इदम् वचनमब्रवीत् यथा राघव निर्मुक्तः शरश्वसनविक्रमः गच्छेत्तद्वद्गमिष्यामि लङ्काम् रावणपालिताम् न हि द्रक्ष्यामि यदि ताम् लङ्कायाम् जनकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीताम् न द्रक्ष्यामि कृतश्रमः बद्ध्वा राक्षसराजानमानयिष्यामि रावणम् सर्वथा कृतकार्योऽहमेष्यामि सह सीतया आनयिष्यामि वा लङ्काम् समुत्पाट्य स रावणाम् एवमुक्त्वा तु हनुमान् वानरो वानरोत्तमः उत्पपाताथ वेगेन वेगवानविचारयन् सुपर्णमिव चात्मानम् मेने स कपिकुञ्जरः समुत्पतति वेगात्तु वेगात्तेन गरोहिणः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः समत्तको यष्टिभगान् पादपान् पुष्पशालिनः उद्वहन्नुर्वेगेन जगाम विमलेऽम्बरे ऊरुवेगोत्थिता वृक्षा मुहूर्तम् कपिमन्वयुः प्रस्थितम् दीर्घमध्वानम् स्वबन्धुमिव बान्धवाः तमूरुवेगोन्मथिताः सालाश्चान्येन गोत्तमाः अनुजग्मुर्हनूमन्तम् सैन्या इव महीपतिम् सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः हनूमान् पर्वताकारो बभूवाद्भुतदर्शनः सारवन्तोऽथ ये वृक्षान्यमज्जल्लवनाम्भसि भयादिव महेन्द्रस्य पर्वतावरुणालये सनानाकुसुमैः कीर्णः कपिः साङ्कुरकोरकैः शुशुभे मेघसङ्काशः खद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः व्यवशीर्यन्तसलिले निवृत्ताः सुहृदो यथा लघुत्वेनोपपन्नम् तद्विचित्रम् सागरे पतत् द्रुमाणाम् विविधम् पुष्पम् कपिवायुसमीरितम् ताराचितमिवाकाशम् प्रबभौ स महार्णवः पुष्पौघेन सुगन्धेन नानावर्णेन वानरः बभौ मेघ इवोद्यन् वै विद्युद्गणविभूषितः तस्य वेगसमुद्भूतैः पुष्पैस्तोयमदृश्यत ताराभिरिव रामाभिरुदिताभिरिवाम्बरम् तस्याम्बरगतौ बाहू ददृशा ते प्रसारितौ पर्वताग्राद्विनिष्क्रान्तौ पञ्चास्याविव पन्नगौ पिबन्निव बभौ चापि सोर्मिजालम् महार्णवम् पिपासुरिव चाकाशम् ददृशे स महाकपिः तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने विप्रकाशे ते पर्वतस्था विवानलौ पिङ्गे पिङ्गाक्षमुख्यस्य बृहती परिमण्डले चक्षुषी सम्प्रकाशे ते चन्द्रसूर्याविव स्थितौ मुखम् नासिकया तस्य ताम्रया ताम्रमा बभौ सन्ध्यया समभिस्पृष्टम् यथा स्यात् सूर्यमण्डलम् लाङ्गूलम् च समाविद्धम् प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितम्
लाङ्गूलचक्रो हनुमान् शुक्लदंष्ट्रोणिलात्मजः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः स्फिग्देशेनातिताम्रेण रराजस महाकपिः महता दारितेनेव गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरम् कक्षान्तरगतो वायुर्जीमूत इव गर्जति खे यथा निपतत्युल्का उत्तरान्ताद्विनिसृता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः पतत्पतङ्गसङ्काशो व्यायतः शुशुभे कपिः प्रवृद्ध इव मातङ्गः कक्ष्यया बध्यमानया उपरिष्टाच्छरीरेण छायया चावगाढया सागरे मारुताविष्टानौरिवासीत्तदा कपिः यम् यम् देशम् समुद्रस्य जगाम स महाकपिः स तु तस्याङ्गवेगेन सोन्माद इव लक्ष्यते सागरस्योर्मिजालानामुरसा शैलवर्ष्मणाम् अभिघ्नंस्तु महावेगः पुप्लुवे स महाकपिः कपिवातश्च बलवान् मेघवातश्च निर्गतः सागरम् भीमनिर्क्रादम् कम्पयामास तुर्भृशम् विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्भसि पुप्लुवे कपिशार्दूलो विकिरन्निव रोदसी मेरुमन्दरसङ्काशानुद्गतान् सुमहार्णवे अत्यक्रामन्महावेगस्तरङ्गान् गणयन्निव तस्य वेगसमुद्घुष्टम् जलम् स जलदम् तदा अम्बरस्थम् विबभ्राजे शरदभ्रमिवाततम् तिमिनक्रझषाः कूर्मा दृश्यन्ते विवृतास्तदा वस्त्रापकर्षणेनेव शरीराणि शरीरिणाम् क्रममाणम् समीक्ष्याथ भुजगाः सागरङ्गमाः व्योम्नितम् कपिशार्दूलम् सुपर्णमिव मेनिरे 10 योजनविस्तीर्णा 30 योजनमायता छाया वानरसिंहस्य जवे चारुतराभवत् श्वेताभ्रघनराजीव वायुपुत्रानुगामिनी तस्य सा शुशुभे छाया पतिता लवणाम्भसि शुशुभे स महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः आपाते पक्षिसङ्घानाम् पक्षिराज इव व्रजन् हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा पाण्डुरारुणवर्णानि नीलमाञ्जिष्ठकानि च कपिनाकृष्यमाणानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव दृश्यते प्लवमानम् तु तम् दृष्ट्वा प्लवगम् त्वरितम् तदा ववृषुस्तत्र पुष्पाणि देवगन्धर्वचारणाः ततापनहितम् सूर्यः प्लवन्तम् वानरेश्वरम् सिषेवे च तदा वायुरामकार्यार्थसिद्धये ऋषयस्तुष्टुवुश्चैनम् प्लवमानम् विहाय सा जगुश्च देवगन्धर्वाः प्रशंसन्तो वनौकसम् नागाश्च तुष्टुवुर्यक्षा रक्षांसि विविधानि च प्रेक्ष्य सर्वे कपिवरम् सहसा विगतक्लमम् तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति इक्ष्वाकुकुलमाणार्थी चिन्तयामास सागरः साहाय्यम् वानरेन्द्रस्य यदि नाहम् हनूमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षता अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः इक्ष्वाकुसचिवश्चायम् तन्नार्हत्यवसादितुम् तथा मया विधातव्यम् विश्रमेत यथा कपिः शेषम् च मयि विश्रान्तः सुखी सोऽतितरिष्यति इति कृत्वा मतिम् साध्वीम् समुद्रश्छन्नमम्भसि हिरण्यनाभम् मैनाकमुवाच गिरिसत्तमम् त्वमिहासुरसङ्घानाम् देवराज्ञा महात्मना पातालनिलयानाम् हि परिघः सन्निवेशितः त्वमेषाम् ज्ञातवीर्याणाम् पुनरेवोत्पतिष्यताम् पातालस्याप्रमेयस्य द्वारमावृत्य तिष्ठसि
तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुम् तस्मात् सञ्चोदयामि त्वामुत्तिष्ठ गिरिसत्तमा स एष कपिशार्दूलस्त्वामुपर्येति वीर्यवान् हनूमान् रामकार्यार्थी भीमकर्माखमाप्लुतः अस्य साह्यम् मया कार्यमिक्ष्वाकुकुलवर्तिनः मम हीक्ष्वाकवः पूज्याः परम् पूज्यतमास्तव कुरु साचिव्यमस्माकम् ननः कार्यमतिक्रमेत् कर्तव्यमकृतम् कार्यम् सताम् मन्युमुदीरयेत् सलिलादूर्ध्वमुत्तिष्ठ तिष्ठ त्वेष कपिस्त्वयि अस्माकमतिथिश्चैव पूज्यश्च प्लवताम् वरः चामीकरमहानाभदेव गन्धर्वसेविता हनूमांस्त्वयि विश्रान्तस्ततः शेषम् गमिष्यति काकुत्स्थस्यानृशंस्यम् च मैथिल्याश्च विवासनम् श्रमम् च प्लवगेन्द्रस्य समीक्ष्योत्थातुमर्हसि हिरण्यगर्भो मैनाको निशम्य लवणाम्भसः उत्पपातजलात्तूर्णम् महाद्रुमलतावृतः ससागरजलम् भित्त्वा बभूवात्युच्छ्रितस्तदा यथा जलधरम् भित्त्वा दीप्तरश्मिर्दिवाकरः समहात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः शातकुम्भमयैः शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैरुल्लिखद्भिरिवाम्बरम् तस्य जाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशम् शस्त्रसङ्काशमभवत्काञ्चनप्रभम् जातरूपमयैः शृङ्गैर्भ्राजमानैर्महाप्रभैः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः समुत्थितमसङ्गेन हनूमानग्रतस्थितम् मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः सतमुच्छ्रितमत्यर्थम् महावेगो महाकपिः उरसा पातयामास जीमूतमिव मारुतः सतदासादितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्य हरेर्वेगम् जहर्षचननाद च तमाकाशगतम् वीरमाकाशे समुपस्थितः प्रीतो हृष्टमनावाक्यमब्रवीत् पर्वतः कपिम् मानुषम् धारयन् रूपमात्मनः शिखरे स्थितः दुष्करम् कृतवान् कर्म त्वमिदम् वानरोत्तमा निपत्य मम शृङ्गेषु सुखम् विश्रम्य गम्यता राघवस्य कुले जातैरुदधिः परिवर्धितः स त्वाम् रामहिते युक्तम् प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यमेष धर्मः सनातनः सोऽयम् तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहम् बहुमानात् प्रचोदितः योजनानाम् शतम् चापि कपिरेष खमाप्लुतः तव सानुष विश्रान्तः शेषम् प्रक्रमतामिति तिष्ठत्वम् हरिशार्दूलमयि विश्रम्य गम्यता तदिदम् गन्धवत्स्वादु कन्दमूलफलम् बहु तदास्वाद्य हरिश्रेष्ठ विश्रान्तोऽथ गमिष्यसि अस्माकमपि सम्बन्धः कपि मुख्यत्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये प्लवगामारुतात्मजा तेषाम् मुख्यतमम् मन्ये त्वामहम् कपिकुञ्जरा अतिथिः किल पूजार्हः प्राकृतोऽपि विजानता धर्मम् जिज्ञासमानेन किम् पुनर्यादृशो भवान् त्वम् हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जरा पूजिते त्वयि धर्मज्ञे पूजाम् प्राप्नोति मारुतः तस्मात् त्वम् पूजनीयो मे शृणु चाप्यत्र कारणम् पूर्वम् कृतयुगे तात पर्वताः पक्षिणो भवन् तेऽपि जग्मुर्दिशः सर्वा गरुडा इव वेगिनः ततस्तेषु प्रयातेषु देवसङ्घाः सहर्षिभिः भूतानि च भयम् जग्मुस्तेषाम् पतनशङ्कया ततः क्रुद्धः सहस्राक्षः पर्वतानाम् शतक्रतुः पक्षांश्चिच्छेद वज्रेण ततः शतसहस्रशः
समामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहम् सहसा क्षिप्तः श्वसनेन महात्मना अस्मिन् लवणतो ये च प्रक्षिप्तः प्लवगोत्तमा गुप्तपक्षः समग्रश्च तव पित्राभिरक्षितः ततोऽहम् मानयामि त्वाम् मान्योऽसि मम मारुते त्वया ममैष सम्बन्धः कपि मुख्यमहागुणः अस्मिन्नेवम् गते कार्ये सागरस्य ममैव च प्रीतिम् प्रीतमनाः कर्तुम् त्वमर्हसि महामते श्रमम् मोक्षय पूजाम् च गृहाण हरिसत्तमा प्रीतिम् च मम मान्यस्य प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपिः श्रेष्ठस्तन्न गोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यम् मन्युरेषोपनीयता त्वरते कार्यकालो मे अहश्चाप्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरा इत्युक्त्वा पाणिना शैलमालभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव सपर्वतसमुद्राभ्याम् बहुमानादवेक्षितः पूजितश्चोपपन्नाभिराशीर्भिरभिनन्दितः अथोर्ध्वम् दूरमागत्य हित्वा शैलमहार्णवौ पितुः पन्थानमासाद्य जगाम विमलेऽम्बरे भूयश्चोर्ध्वम् गतिम् प्राप्य गिरिम् तमवलोकयन् वायुसूनुर्निरालम्बो जगाम कपिकुञ्जरः तद्वितीयम् हनुमतो दृष्ट्वा कर्म सुदुष्करम् प्रशशंसुः सर्वे सिद्धाश्च परमर्षयः देवताश्चाभवन् हृष्टास्तत्र स्थास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः उवाच वचनम् धीमान् परितोषात् स गद्गदम् सुनाभम् पर्वतश्रेष्ठम् स्वयमेव शचीपतिः हिरण्यनाभशैलेन्द्र परितुष्टोऽस्मि ते भृशम् अभयम् ते प्रयच्छामि गच्छ सौम्य यथा सुखम् साह्यम् कृतम् ते सुमहद्विश्रान्तस्य हनूमतः क्रमतो योजनशतम् निर्भयस्य भये सति रामस्यैष हितायैव याति दाशरथेः कपिः सत्क्रियाम् कुर्वता शक्त्या तोषितोऽस्मि दृढम् त्वया स तत्प्रहर्षमलभद्विपुलम् पर्वतोत्तमः देवतानाम् पतिम् दृष्ट्वा परितुष्टम् शतक्रतुम् स वै दत्तवरः शैलो बभूवावस्थितस्तदा हनूमांश्च मुहूर्तेन व्यतिचक्रामसागरम् ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशाम् सुरसाम् नागमातरम् अयम् वातात्मजः श्रीमान् प्लवते सागरोपरि हनूमान्नाम तस्य त्वम् मुहूर्तम् विघ्नमाचर राक्षसम् रूपमास्थाय सुघोरम् पर्वतोपमम् दंष्ट्राकरालम् पिङ्गाक्षम् वक्त्रम् कृत्वा नभस्पृशम् बलमिच्छामहे ज्ञातुम् भूयश्चास्य पराक्रमम् त्वाम् विजेष्यत्युपायेन विषादम् वा गमिष्यति एवमुक्ता तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रती राक्षसम् वपुः विकृतम् च विरूपम् च सर्वस्य च भयावहम् प्लवमानम् हनूमन्तमावृत्येदमुवाचः मम भक्ष्यः प्रदिष्टस्त्वमीश्वरैर्वानरर्षभ अहम् त्वाम् भक्षयिष्यामि प्रविशेदम् ममाननम् वर एष पुरा दत्तो मम धात्रेति सत्वरा व्यादाय वक्त्रम् विपुलम् स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया प्रहृष्टवदनोऽब्रवीत् रामो दाशरथिर्नाम प्रविष्टो दण्डकावनम् लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्याः सकाशम् दूतोऽहम् गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साह्यम् विषयवासिनी अथवा मैथिलीम् दृष्ट्वा रामम् चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रम् सत्यम् प्रतिशृणोमि ते
एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेन्माम् कश्चिदेशवरो मम तम् प्रयान्तम् समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् बलम् जिज्ञासमाना सा नागमाता हनूमतः निविश्य वदनम् मेद्य गन्तव्यम् वानरोत्तमा वर एष पुरा दत्तो मम धात्रेति सत्वरा व्यादाय विपुलम् वक्त्रम् स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः अब्रवीत् कुरु वै वक्त्रम् येन माम् विषहिष्यसि इत्युक्त्वा सुरसाम् क्रुद्धो दशयोजनमायता दशयोजनविस्तारो हनूमानभवत्तदा तम् दृष्ट्वा मेघसङ्काशम् दशयोजनमायतम् चकार सुरसाप्यास्यम् 20 योजनमायतम् हनूमांस्तु ततः क्रुद्धस्त्रिंशद्योजनमायतः चकार सुरसा वक्त्रम् 40 तथोच्छ्रितम् बभूव हनुमान् वीरः 50 योजनोच्छ्रितः चकार सुरसा वक्त्रम् 60 योजनमुच्छ्रितम् तदैव हनुमान् वीरः 70 योजनोच्छ्रितः चकार सुरसा वक्त्रम् 80 योजनोच्छ्रितम् हनूमाननलप्रख्यो 90 योजनोच्छ्रितः चकार सुरसा वक्त्रम् 100 योजनमायतम् तद्दृष्ट्वा व्यादितम् त्वास्यम् वायुपुत्रः स बुद्धिमान् दीर्घजिह्वम् सुरसया सुभीमम् नरकोपमम् ससङ्क्षिप्यात्मनः कायम् जीमूत इव मारुतिः तस्मिन्मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः सोऽभिपद्याथ तद्वक्त्रम् निष्पत्य च महाबलः अन्तरिक्षे स्थितः श्रीमानिदम् वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रम् दाक्षायणि नमोऽस्तु ते गमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव तम् दृष्ट्वा वदनान्मुक्तम् चन्द्रम् राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखम् समानय च वैदेहीम् राघवेण महात्मना तत्तृतीयम् हनुमतो दृष्ट्वा कर्म सुदुष्करम् साधु साध्विति भूतानि प्रशशंसुस्तदा हरिम् ससागरमनाधृश्यमभ्येत्यवरुणालयम् जगामाकाशमाविश्य वेगेन गरुडोपमः सेविते वारिधाराभिः पतगैश्च निषेविते चरिते कैशिकाचार्यैरैरावत निषेविते सिंहकुञ्जरशार्दूलपतगोरगवाहनैः विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते वज्राशनि समस्पर्शैः पावकैरिव शोभिते कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरधिष्ठिते वहता हव्यमत्यन्तम् सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्कतारागणविभूषिते महर्षिगणगन्धर्वनागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिषेविते देवराजगजाक्रान्ते चन्द्रसूर्यपथे शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीरैर्विद्याधरगणैर्वृते जगामवायुमार्गे च गरुत्मानिव मारुतिः हनुमान् मेघजालानि प्राकर्षन्मारुतो यथा कालागुरुसवर्णानि रक्तपीतसितानि च कपिनाकृष्यमाणानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रावृषीन्दुरिवाभाति निष्पतन् प्रविशंस्तदा प्रदृश्यमानः सर्वत्र हनूमान् मारुतात्मजः भेजेऽम्बरम् निरालम्बम् पक्षयुक्त इवाद्रिराट् प्लवमानम् तु तम् दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता इदम् मम महासत्त्वम् चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् छायायाम् गृह्यमाणायाम् चिन्तयामास वानरः
समाक्षिप्तोऽस्मि सहसा पङ्गूकृतपराक्रमः प्रतिलोमेन वातेन महानौरिव सागरे तिर्यगूर्ध्वमधश्चैव वीक्षमाणस्तदा कपिः ददर्श समहासत्त्वमुत्थितम् लवणाभसि तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननाम् कपिराज्ञा यथाख्यातम् सत्त्वमद्भुतदर्शनम् छायाग्राहि महावीर्यम् तदिदम् नात्र संशयः सताम् बुद्ध्वार्थतत्त्वेन सिंहिकाम् मतिमान् कपिः व्यवर्धत महाकायः प्रावृषीव बलाहकः तस्य साकायमुद्वीक्ष्य वर्धमानम् महाकपेः वक्त्रम् प्रसारयामास पातालाम्बरसन्निभम् घनराजीव गर्जन्ती वानरम् समभिद्रवत् सददर्श ततस्तस्या विकृतम् सुमहन्मुखम् कायमात्रम् च मेधावी मर्माणि च महाकपिः स तस्या विकृते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानम् निपपात महाकपिः आस्ये तस्या निमज्जन्तम् ददृशुः सिद्धचारणाः ग्रस्यमानम् यथा चन्द्रम् पूर्णम् पर्वणि राहुणा ततस्तस्या नखैस्तीक्ष्णैर्मर्माण्युत्कृत्य वानरः उत्पपाताथ वेगेन मनः सम्पात विक्रमः ताम् तु दिष्ट्या च धृत्या च दाक्षिण्येन निपात्य सः कपिप्रवीरो वेगेन ववृधे पुनरात्मवान् हृतहृत्सा हनुमता पपात विधुराम्भसि स्वयम्भुवैव हनुमान् सृष्टस्तस्या निपातने ताम् हताम् वानरेणाशु पतिताम् वीक्ष्य सिंहिकाम् भूतान्याकाशचारीणि तमूचः प्लवगोत्तमम् भीममद्य कृतम् कर्म महत्सत्त्वम् त्वया हतम् साधयार्थमभिप्रेतमनिष्टम् प्लवताम्बरा यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यम् सकर्मसु न सीदति सतैः सम्पूजितः पूज्यः प्रतिपन्नः प्रयोजनैः जगामाकाशमाविश्य पन्नगाशनवत्कपिः प्राप्तभूयिष्ठपारस्तु सर्वतः परिलोकयन् योजनानाम् शतस्यान्ते वनराजीम् ददर्शसः ददर्श च पतन्नेव विविधद्रुमभूषितम् द्वीपम् शाखामृगश्रेष्ठो मलयोपवनानि च सागरम् सागरानूपान् सागरानूपजान् द्रुमान् सागरस्य च पत्नीनाम् मुखान्यपि विलोकयत् स महामेघसङ्काशम् समीक्ष्यात्मानमात्मवान् निरुन्धम् तमिवाकाशम् चकारमतिमान्मतिम् कायवृद्धिम् प्रवेगम् च मम दृष्ट्वैव राक्षसाः मयि कौतूहलम् कुर्युरिति मेने महामतिः ततः शरीरम् संक्षिप्य तन्महीधरसन्निभम् पुनः प्रकृतिमापेदे वीतमोह इवात्मवान् तद्रूपमति संक्षिप्य हनूमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य बलिवीर्यहरो हरिः स चारुणानाविधरूपधारी परम् समासाद्य समुद्रतीरम् परैरशक्यम् प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः ततः सलम्बस्य गिरेः समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनारिकेले महाभ्रकूटप्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरम् समीक्ष्य लङ्काम् गिरिवर्यमूर्ध्नि कपिस्तु तस्मिन्निपपात पर्वते विधूय रूपम् यथयन्मृगद्विजान् ससागरम् दानवपन्नगायुतम् बलेन विक्रम्य महोर्मिमालिनम् निपत्य तीरे च महोदधेस्तदा ददर्श लङ्काममरावतीमिव इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे प्रथमः सर्गः।